अथ श्रीकृष्णाष्टकं वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ श्रीपुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवं यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ श्रीपुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवं यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ श्रीपुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कोटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसमा श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसमा श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्रान्थं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्रान्थं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्रान्थं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं। पुण्य प्रातरुत्थाय य पठेत् कोटिजन्म कृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय य पठेत् कोटिजन्म कृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्कासं हारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरमा कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिञ्चावचूर्णाङ्गं कृष्णं वन्दे जगद्गुरुं। उत्फुल्लपद्मपत्राञ्छं नीलजीमूतसत्रिवम यादवानाम शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानामकुचद्वन्द्वो कुङ्कुमङ्कितवक्षसम श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्सुसङ्कं मयूरसङ्कं वानमालाविराजितं शङ्खचक्रधरमदेवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्य प्रातरुत्थाय य पठेत् कोटिजन्म कृतं पापं स्मरेण विनश्यति। इति श्रीकृष्णाष्टकं सम्पूर्णम्।